ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र नियन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 18 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयं तत्र आदौ कुभि इति धातोः रूपाणि उक्तवन्तः। नाम आच्छादनार्थे कुबि इति धातुः कुभि इति रूपेणापि कैश्चित् पठ्यते इति उक्तम्। तदनन्तरं लुबितुबि अदर्शने अर्दने इति एके, ततः ह्लपव्यक्तायां वाचि, ततः क्लप इति केचन कथयन्ति अत्र, ततः चुटिछेदने, इलप्रेरणे, म्रक्षम्लेच्छने, म्लेच्छव्यक्तायां वाचि, ब्रूसहिंसायाम् एते धातवः पठिताः। तत्र गतपाठे व्याख्यापङ्क्तिः या कापि न स्पृष्टा, एतावान् विषयः गते पाठे प्रवृत्तः। अयम् 18 पाठः अभूत्। अधुना तावत् चुरादिप्रकरणस्यास्य 19 पाठः अस्माकं क्रमे आरब्धो भवति। 19 अस्मिन् पाठे तदेव हिंसार्थकं यद्धातुद्वयं गतपाठे आरब्धं तयोः अपरः धातुः बर्हहिंसायाम् इति अस्माभिः पठनीयः वर्तते। तत्र णिचि सति बर्हि इति धातुः सम्पद्यते। अस्य लटिपरस्मैपदपक्षे बर्हयति, बर्हयतः, बर्हयन्ति, बर्हयसि, बर्हयथः, बर्हयथ, बर्हयामि, बर्हयावः, बर्हयामः। अपि च एतद्धातु द्वारा अस्माकं क्रमे तदेव चुरादिप्रकरणस्य 19 पाठः आरब्धः भवति इत्यपि उक्तमेव। अस्तु, आत्मनेपदपक्षे बर्हयते, बर्हयेते, बर्हयन्ते, बर्हयसे, बर्हयेथे, बर्हयध्वे, बर्हये, बर्हयावहे, बर्हयामहे। लीटि परस्मैपदपक्षे बर्हयाञ्चकार, बर्हयाञ्चक्रतुः, बर्हयाञ्चक्रुः, बर्हयाञ्चकर्थ, बर्हयाञ्चक्रथुः, बर्हयाञ्चक्र, बर्हयाञ्चकार, बर्हयाञ्चकर, बर्हयाञ्चकृव, बर्हयाञ्चकृम। ततः भुवः अनुप्रयोगे बर्हयां बभूव, बर्हयां बभूवतुः, बर्हयां बभूवुः, बर्हयां बभूविथ, बर्हयां बभूवथुः, बर्हयां बभूव, बर्हयां बभूव, बर्हयां बभूविव, बर्हयां बभूविम। असः अनुप्रयोगे बर्हयामास, बर्हयामासतुः, बर्हयामासुः, बर्हयामासिथ, बर्हयामासथुः, बर्हयामास, बर्हयामास, बर्हयामासिव, बर्हयामासिव। लुटिपरस्मैपदपक्षे बर्हिता, बर्हयिता, बर्हयितारौ, बर्हयितारः, बर्हयितासि, बर्हयितास्थः, नैव लिटि आत्मनेपदपक्षे अपि वक्तव्यानि खलु। बर्हयाञ्चक्रे, बर्हयाञ्चक्राते, बर्हयाञ्चक्रिरे, बर्हयाञ्चकृषे, बर्हयाञ्चक्राथे, बर्हयाञ्चकृध्वे, बर्हयाञ्चक्रे, बर्हयाञ्चकृवहे, बर्हयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे बर्हयिता, बर्हयितारौ, बर्हयितारः, बर्हयितासि, बर्हयितास्थः, बर्हयितास्था, बर्हयितास्मि, बर्हयितास्वः, बर्हयितास्मः। आत्मनेपदपक्षे बर्हयिता, बर्हयितारौ, बर्हयितारः,
बरहयिता से बरहयिता साथे बरहयिता द्वे बरहयिता है बरहयिता स्वहे बरहयिता स्महे लृटि परस्मैपदपक्षे बरहयिष्यति बरहयिष्यतः बरहयिष्यन्ति बरहयिष्यसि बरहयिष्यथः बरहयिष्यथा बरहयिष्यामि बरहयिष्यावः बरहयिष्यामः आत्मनेपदपक्षे बरहयिष्यते बरहयिष्येते बरहयिष्यन्ते बरहयिष्यसे बरहयिष्येथे बरहयिष्यद्वे बरहयिष्ये बरहयिष्यावहे बरहयिष्यामहे लोटि परस्मैपदपक्षे बरहयतु बरहयतात् बरहयतां बरहयन्तु बरहय बरहयतात् बरहयतं बरहयता बरहयाणि बरहयाव बरहयाम आत्मनेपदपक्षे बरहयतां बरहयेतां बरहयन्तां बरहयस्व बरहयेथां बरहयध्वं बरहयै बरहयावहै बरहयामहै लङि परस्मैपदपक्षे अबर्हयत् अबर्हयताम् अबर्हयन् अबर्हयः अबर्हयतम् अबर्हयता अबर्हयम् अबर्हयाव अबर्हयाम आत्मनेपदपक्षे अबर्हयता अबर्हयेताम् अबर्हयन्त अबर्हयथाः अबर्हयेथाम् अबर्हयध्वम् अबर्हये अबर्हयावहि अबर्हयामहि विधिलिङ्गि परस्मैपदपक्षे बर्हयेत् बर्हयेतां बर्हयेयुः बर्हयेः बर्हयेतं बर्हयेता बर्हयेयं बर्हयेव बर्हयेम आत्मनेपदपक्षे बर्हयेत बर्हयेयातां बर्हयेरन् बर्हयेथाः बर्हयेयाथां बर्हयेध्वं बर्हयेय बर्हयेवहि बर्हयेमहि आशीलिङ्गि परस्मैपदपक्षे बर्ह्यात् बर्ह्यास्तां बर्ह्यासुः बर्ह्याः बर्ह्यास्तं बर्ह्यास्ता बर्ह्यासं बर्ह्यास्व बर्ह्यास्म आत्मनेपदपक्षे बर्हयिषीष्ट बर्हयिषीयास्तां बर्हयिषीरन् बर्हयिषीष्ठाः बर्हयिषीयास्तां बर्हयिषीध्वं बर्हयिषीय बर्हयिषीवहि बर्हयिषीमहि लुङि परस्मैपदपक्षे अबबर्हत् अबबर्हताम् अबबर्हन् अबबर्हः अबबर्हतम् अबबर्हता अबबर्हम् अबबर्हाव अबबर्हाम आत्मनेपदपक्षे अबबर्हता अबबर्हेताम् अबबर्हन्त अबबर्हथाः अबबर्हेथाम् अबबर्हध्वम् अबबर्हे अबबर्हावहि अबबर्हामहि लृङि परस्मैपदपक्षे अबर्हयिष्यत् अबर्हयिष्यताम् अबर्हयिष्यन् अबर्हयिष्यता नैव अबर्हयिष्यः अबर्हयिष्यतम् अबर्हयिष्यता अबर्हयिष्यम् अबर्हयिष्याव अबर्हयिष्याम आत्मनेपदपक्षे अबर्हयिष्यता अबर्हयिष्येताम् अबर्हयिष्यन्त अबर्हयिष्यथाः अबर्हयिष्येथाम् अबर्हयिष्यध्वम् अबर्हयिष्ये अबर्हयिष्यावहि अबर्हयिष्यामहि इति अग्रे उच्यते केचिदिह गर्जशब्दे गर्ध अभिकाङ्क्षायाम् इति पठन्ति अस्तु तर्हि आदौ गर्ज इत्येतस्य वदामः शब्दार्थकं तस्य चेत् रूपाणि नाम अणिचि सति गर्जि इति धातुः भवति अतः लटि परस्मैपदपक्षे गर्जयति गर्जयतः गर्जयन्ति गर्जयसि गर्जयथः गर्जयथ गर्जयामि गर्जयावः गर्जयामः आत्मनेपदपक्षे गर्जयते गर्जयेते गर्जयन्ते गर्जयसे गर्जयेथे गर्जयध्वे गर्जये गर्जयावहि गर्जयावहे गर्जयामहे ततः लिटि परस्मैपदपक्षे गर्जयाञ्चकार गर्जयाञ्चक्रतुः गर्जयाञ्चक्रुः गर्जयाञ्चकर्थ गर्जयाञ्चक्रतुः गर्जयाञ्चक्र गर्जयाञ्चकार गर्जयाञ्चकर गर्जयाञ्चक्रुव गर्जयाञ्चक्रुम आत्मनेपदपक्षे नैव भुवः अनुप्रयोगे गर्जयां बभूव गर्जयां बभूवतुः गर्जयां बभूवुः गर्जयां बभूविथ गर्जयां बभूवथुः गर्जयां बभूव गर्जयां बभूव गर्जयां बभूविव गर्जयां बभूविम असः अनुप्रयोगे गर्जयामास गर्जयामासतुः गर्जयामासुः गर्जयामासिथ गर्जयामासथुः गर्जयामास
गर्जयामास गर्जयामासिव गर्जयामासिम। आत्मनेपदपक्षे गर्जयान् चक्रे गर्जयान् चक्राते गर्जयान् चक्रिरे, गर्जयान् चक्रुषे गर्जयान् चक्राथे गर्जयान् चक्रुष्ठे, गर्जयान् चक्रे गर्जयान् चक्रिवहे गर्जयान् चक्रिमहे। ततः लुटिपरस्मैपदपक्षे गर्जयिता गर्जयितारौ गर्जयितारः, गर्जयितासि गर्जयितास्थः गर्जयितास्था, गर्जयितास्मि गर्जयितास्वः गर्जयितास्मः। आत्मनेपदपक्षे गर्जयिता गर्जयितारौ गर्जयितारः, गर्जयितासे गर्जयितासाथे गर्जयिताद्वे, गर्जयिताहे गर्जयितास्वहे गर्जयितास्महे। ततः लृटिपरस्मैपदपक्षे गर्जयिष्यति गर्जयिष्यतः गर्जयिष्यन्ति, गर्जयिष्यसि गर्जयिष्यथः गर्जयिष्यथ, गर्जयिष्यामि गर्जयिष्यावः गर्जयिष्यामः। आत्मनेपदपक्षे गर्जयिष्यते गर्जयिष्येते गर्जयिष्यन्ते, गर्जयिष्यसे गर्जयिष्येथे गर्जयिष्यध्वे, गर्जयिष्ये गर्जयिष्यावहे गर्जयिष्यामहे। ततः लोटिपरस्मैपदपक्षे गर्जयतु गर्जयतात् गर्जयतां गर्जयन्तु, गर्जय गर्जयतात् गर्जयतं गर्जयत, गर्जयानि गर्जयाव गर्जयाम। आत्मनेपदपक्षे गर्जयतां गर्जयेतां गर्जयन्तां, गर्जयस्व गर्जयेधां गर्जयध्वं, गर्जयै गर्जयावहै गर्जयामहै। ततः लङिपरस्मैपदपक्षे अगर्जयत् अगर्जयताम् अगर्जयन्, अगर्जयः अगर्जयतम् अगर्जयत, अगर्जयम् अगर्जयाव अगर्जयाम। आत्मनेपदपक्षे अगर्जयत अगर्जयेताम् अगर्जयन्ता, अगर्जयथाः अगर्जयेथाम् अगर्जयध्वम्, अगर्जये अगर्जयावहि अगर्जयामहि। ततः विधिलिङ्गिपरस्मैपदपक्षे गर्जयेत् गर्जयेतां गर्जयेयुः, गर्जयेः गर्जयेतं गर्जयेत, गर्जयेयं गर्जयेव गर्जयेम। आत्मनेपदपक्षे गर्जयेता गर्जयेयातां गर्जयेरन्, गर्जयेथाः गर्जयेयाथां गर्जयेध्वं, गर्जयेय गर्जयेवहि गर्जयेमहि। आशीलिङ्गिपरस्मैपदपक्षे गर्ज्यात् गर्ज्यास्तां गर्ज्यासुः, गर्ज्याः गर्ज्यास्तं गर्ज्यास्ता, गर्ज्यासं गर्ज्यास्व गर्ज्यास्म। आत्मनेपदपक्षे गर्जयिषीष्ठ गर्जयिषीयास्तां गर्जयिषीरन्, गर्जयिषीष्ठाः गर्जयिषीयास्थां गर्जयिषीढ्वं, गर्जयिषीय गर्जयिषीवहि गर्जयिषीमहि। लुङिपरस्मैपदपक्षे अजगर्जत् अजगर्जताम् अजगर्जन्, अजगर्जः अजगर्जतम् अजगर्जत, अजगर्जम् अजगर्जाव अजगर्जाम। आत्मनेपदपक्षे अजगर्जत अजगर्जेताम् अजगर्जन्त, अजगर्जथाः अजगर्जेथाम् अजगर्जध्वम्, अजगर्जे अजगर्जावहि अजगर्जामहि। ततः लृटिपरस्मैपदपक्षे अगर्जयिष्यत् अगर्जयिष्यताम् अगर्जयिष्यन्, अगर्जयिष्यः अगर्जयिष्यतम् अगर्जयिष्यत, अगर्जयिष्यम् अगर्जयिष्याव अगर्जयिष्याम। आत्मनेपदपक्षे अगर्जयिष्यत अगर्जयिष्येताम् अगर्जयिष्यन्त, अगर्जयिष्यथाः अगर्जयिष्येथाम् अगर्जयिष्यध्वम्, अगर्जयिष्ये अगर्जयिष्यावहि अगर्जयिष्यामहि। क्षन्तव्यः। अग्रे अत्र केचन गर्ध इति रूपेणापि पठन्ति। उक्तं खलु केचिदिह गर्ज गर्द इति आदौ अस्ति, गर्द इत्यपि अस्ति, तस्य ण्यन्तः गर्दि इति रूपं भवति। तस्य लटिपरस्मैपदपक्षे गर्दयति गर्दयतः गर्दयन्ति, गर्दयसि गर्दयथः गर्दयथ, गर्दयामि गर्दयावः गर्दयामः। आत्मनेपदपक्षे गर्दयते गर्दयेते गर्दयन्ते, गर्दयसे गर्दयेथे गर्दयध्वे, गर्दये गर्दयावहे गर्दयामहे। लिटिपरस्मैपदपक्षे गर्दयान् चकार गर्दयान् चक्रतुः गर्दयान् चक्रुः, गर्दयान् चकर्थ गर्दयान् चक्रतुः गर्दयान् चक्र, गर्दयान् चकार गर्दयान् चकर गर्दयान् चक्रुव गर्दयान् चक्रिम। भुवः अनुप्रयोगे गर्दयान् बभूव गर्दयान् बभूवतुः गर्दयान् बभूवुः, गर्दयान् बभूविथ गर्दयान् बभूवतुः गर्दयान् बभूव, गर्दयान् बभूव गर्दयान् बभूविव गर्दयान् बभूविम। असः अनुप्रयोगे गर्दयामास गर्दयामासतुः गर्दयामासुः, गर्दयामासिथ गर्दयामासथुः गर्दयामास,
गर्दयामास गर्दयामासिव गर्दयामासिम आत्मनेपदपक्षे गर्दयां चक्रे गर्दयां चक्राते गर्दयां चक्रिरे गर्दयां चकृषे गर्दयां चक्राथे गर्दयां चक्रुभे गर्दयां चक्रे गर्दयां चक्रुभे गर्दयां चक्रिमहे। ततः लुटि परस्मैपदपक्षे गर्दयिता गर्दयितारो गर्दयितारः गर्दयितासि गर्दयितास्तः गर्दयितास्था गर्दयितास्मि गर्दयितास्वः गर्दयितास्मः। आत्मनेपदपक्षे गर्दयिता गर्दयितारो गर्दयितारः गर्दयितासे गर्दयितासाथे गर्दयिताध्वे गर्दयिताहे गर्दयितास्वहे गर्दयितास्महे। लृटि परस्मैपदपक्षे गर्दयिष्यति गर्दयिष्यतः गर्दयिष्यन्ति गर्दयिष्यसि गर्दयिष्यथः गर्दयिष्यथ गर्दयिष्यामि गर्दयिष्यावः गर्दयिष्यामः। आत्मनेपदपक्षे गर्दयिष्यते गर्दयिष्येते गर्दयिष्यन्ते गर्दयिष्यसे गर्दयिष्येथे गर्दयिष्यध्वे गर्दयिष्ये गर्दयिष्यावहे गर्दयिष्यामहे। लोटि परस्मैपदपक्षे गर्दयतु गर्दयतात् गर्दयतां गर्दयन्तु गर्दय गर्दयतात् गर्दयतं गर्दयता गर्दयानि गर्दयाव गर्दयाम। आत्मनेपदपक्षे गर्दयतां गर्दयेतां गर्दयन्तां गर्दयस्व गर्दयेथां गर्दयध्वं गर्दयै गर्दयावहै गर्दयामहै। ततः लङि परस्मैपदपक्षे अगर्दयत् अगर्दयताम् अगर्दयन् अगर्दयः अगर्दयतम् अगर्दयत अगर्दयम् अगर्दयाव अगर्दयाम। आत्मनेपदपक्षे अगर्दयता अगर्दयेताम् अगर्दयन्त अगर्दयथाः अगर्दयेथाम् अगर्दयध्वम् अगर्दये अगर्दयावहि अगर्दयामहि। ततः विधिलिङि परस्मैपदपक्षे गर्दयेत गर्दयेतां गर्दयेयुः गर्दयेः गर्दयेतं गर्दयेत गर्दयेयं गर्दयेव गर्दयेम। आत्मनेपदपक्षे गर्दयेत गर्दयेयातां गर्दयेरन् गर्दयेथाः गर्दयेयाथां गर्दयेध्वं गर्दयेय गर्दयेवहि गर्दयेमहि। ततः लुङि परस्मैपदपक्षे गर्द्यात् नैव आशीलिङि परस्मैपदपक्षे गर्द्यात् गर्द्यास्तां गर्द्यासुः गर्द्याः गर्द्यास्तं गर्द्यास्ता गर्द्यासं गर्द्यास्व गर्द्यास्म। आत्मनेपदपक्षे गर्दयिषीष्ट गर्दयिषीयास्तां गर्दयिषीरन् गर्दयिषीष्ठाः गर्दयिषीयास्थां गर्दयिषीध्वं गर्दयिषीय गर्दयिषीवहि गर्दयिषीमहि। ततः लङि परस्मैपदपक्षे अजगर्दत् क्षन्तव्य लुङि परस्मैपदपक्षे अजगर्दत् अजगर्दताम् अजगर्दन् अजगर्दः अजगर्दतम् अजगर्दत अजगर्दम् अजगर्दाव अजगर्दाम। आत्मनेपदपक्षे अजगर्दत अजगर्देताम् अजगर्दन्त अजगर्दथाः अजगर्देथाम् अजगर्दध्वम् अजगर्दे अजगर्दावहि अजगर्दामहि। लृङि परस्मैपदपक्षे अजगर्द क्षन्तव्यः आम् सम्यक् उक्तानि। लृङि परस्मैपदपक्षे अगर्दयिष्यत् अगर्दयिष्यताम् अगर्दयिष्यन् अगर्दयिष्यः अगर्दयिष्यतम् अगर्दयिष्यत अगर्दयिष्यम् अगर्दयिष्याव अगर्दयिष्याम। आत्मनेपदपक्षे अगर्दयिष्यत अगर्दयिष्येताम् अगर्दयिष्यन्त अगर्दयिष्यथाः अगर्दयिष्येथाम् अगर्दयिष्यध्वम् अगर्दयिष्ये अगर्दयिष्यावहि अगर्दयिष्यामहि इति। अग्रे उक्तं गर्ध अभिकाङ्क्षायाम् इति पठन्ति। अस्तु अणिचि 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 सति गर्धि इति धातुः भवति। तस्य लटि परस्मैपदपक्षे गर्धयति गर्धयतः गर्धयन्ति गर्धयसि गर्धयथः गर्धयथ गर्धयामि गर्धयावः गर्धयामः। आत्मनेपदपक्षे गर्धयते गर्धयेते गर्धयन्ते गर्धयसे गर्धयेथे गर्धयध्वे गर्धये गर्धयावहे गर्धयामहे। ततः लिटि परस्मैपदपक्षे गर्धयाञ्चकार गर्धयाञ्चक्रतुः गर्धयाञ्चक्रुः गर्धयाञ्चकर्थ गर्धयाञ्चक्रतुः गर्धयाञ्चक्र गर्धयाञ्चकार गर्धयाञ्चकर गर्धयाञ्चकृभ गर्धयाञ्चकृभ।
भुवः अनुप्रयोगे गर्धयां बभूव गर्धयां बभूवतुः गर्धयां बभूवुः गर्धयां बभूविथ गर्धयां बभूव थुः गर्धयां बभूव गर्धयां बभूव गर्धयां बभूविव गर्धयां बभूविम। असः अनुप्रयोगे गर्धयामास गर्धयामासतुः गर्धयामासुः गर्धयामासिथ गर्धयामासथुः गर्धयामास गर्धयामास गर्धयामासिव गर्धयामासिम। ततः लुटि परस्मैपदपक्षे गर्धयिता नैव लिटि आत्मनेपदपक्षे गर्धयां चक्रे गर्धयां चक्राते गर्धयां चक्रिरे गर्धयां चकृषे गर्धयां चक्राते गर्धयां चकृढ्वे गर्धयां चक्रे गर्धयां चक्रुवहे गर्धयां चक्रुमहे। ततः लोटि परस्मैपदपक्षे गर्धयिता गर्धयितारौ गर्धयितारः गर्धयितासि गर्धयितास्थः गर्धयितास्था गर्धयितास्मि गर्धयितास्वः गर्धयितास्मः। आत्मनेपदपक्षे गर्धयिता गर्धयितारौ गर्धयितारः गर्धयितासे गर्धयितासाथे गर्धयिताध्वे गर्धयिताहे गर्धयितास्वहे गर्धयितास्महे। ततः लृटि परस्मैपदपक्षे गर्धयिष्यति गर्धयिष्यतः गर्धयिष्यन्ति गर्धयिष्यसि गर्धयिष्यथः गर्धयिष्यथ गर्धयिष्यामि गर्धयिष्यावः गर्धयिष्यामः। आत्मनेपदपक्षे गर्धयिष्यते गर्धयिष्येते गर्धयिष्यन्ते गर्धयिष्यसे गर्धयिष्येथे गर्धयिष्यध्वे गर्धयिष्ये गर्धयिष्यावहे गर्धयिष्यामहे। ततः लोटि परस्मैपदपक्षे गर्धयतु गर्धयतात् गर्धयतां गर्धयन्तु गर्धय गर्धयतात् गर्धयतं गर्धयत गर्धयानि गर्धयाव गर्धयाम। आत्मनेपदपक्षे गर्धयतां गर्धयेतां गर्धयन्तां गर्धयस्व गर्धयेथां गर्धयध्वं गर्धयै गर्धयावहै गर्धयामहै। ततः लङि परस्मैपदपक्षे अगर्धयत् अगर्धयताम् अगर्धयन् अगर्धयः अगर्धयतम् अगर्धयत अगर्धयम् अगर्धयाव अगर्धयाम। आत्मनेपदपक्षे अगर्धयत अगर्धयेताम् अगर्धयन्त अगर्धयथाः अगर्धयेथाम् अगर्धयध्वम् अगर्धये अगर्धयावहि अगर्धयामहि। विधिलिङि परस्मैपदपक्षे गर्धयेत् गर्धयेतां गर्धयेयुः गर्धयेः गर्धयेतं गर्धयेत गर्धयेयं गर्धयेव गर्धयेम। आत्मनेपदपक्षे गर्धयेत गर्धयेयातां गर्धयेरन् गर्धयेथाः गर्धयेयाथां गर्धयेध्वं गर्धयेय गर्धयेवहि गर्धयेमहि। आशीर्लिङि परस्मैपदपक्षे गर्ध्यात् गर्ध्यास्तां गर्ध्यासुः गर्ध्याः गर्ध्यास्तं गर्ध्यास्त गर्ध्यासं गर्ध्यास्व गर्ध्यास्म। आत्मनेपदपक्षे गर्धयिषीष्ट गर्धयिषीयास्तां गर्धयिषीरन् गर्धयिषीष्ठाः गर्धयिषीयास्थां गर्धयिषीढ्वं गर्धयिषीय गर्धयिषीवहि गर्धयिषीमहि। ततः लुङि परस्मैपदपक्षे अजगर्धत् अजगर्धताम् अजगर्धन् अजगर्थः अजगर्धतम् अजगर्धत अजगर्धम् अजगर्धाव अजगर्धाम। आत्मनेपदपक्षे अजगर्धत अजगर्धेताम् अजगर्धन्त अजगर्धथाः अजगर्धेथाम् अजगर्धध्वम् अजगर्धे अजगर्धावहि अजगर्धामहि। लृङि परस्मैपदपक्षे अगर्धयिष्यत् अगर्धयिष्यताम् अगर्धयिष्यन् अगर्धयिष्यः अगर्धयिष्यतम् अगर्धयिष्यत अगर्धयिष्यम् अगर्धयिष्याव अगर्धयिष्याम। आत्मनेपदपक्षे अगर्धयिष्यत अगर्धयिष्येताम् अगर्धयिष्यन्त अगर्धयिष्यथाः अगर्धयिष्येथाम् अगर्धयिष्यध्वम् अगर्धयिष्ये अगर्धयिष्यावहि अगर्धयिष्यामहि। तदनन्तरम् अग्रे धातुः भवति गुर्दपूर्वनिकेतने नाम प्राक्तन आवासार्थे अथवा व्यवहारविशेषार्थे अकर्मकः अण्यन्तः गुर्दि इति धातुः सिद्धः भवति। अस्य
लटि परस्मैपदपक्षे गुर्दयति गुर्दयतः गुर्दयन्ति गुर्दयसि गुर्दयथः गुर्दयथ गुर्दयामि गुर्दयावः गुर्दयामः आत्मनेपदपक्षे गुर्दयते गुर्दयेते गुर्दयन्ते गुर्दयसे गुर्दयेथे गुर्दयध्वे गुर्दये गुर्दयावहे गुर्दयामहे। ततः लिटि परस्मैपदपक्षे गुर्दयान् चकार गुर्दयान् चक्रतुः गुर्दयान् चक्रुः गुर्दयान् चकर्थ गुर्दयान् चक्रतुः गुर्दयान् चक्र गुर्दयान् चकार गुर्दयान् चकर गुर्दयान् चक्रुव गुर्दयान् चक्रुम। भुवः अनुप्रयोगे गुर्दयां बभूव गुर्दयां बभूवतुः गुर्दयां बभूवुः गुर्दयां बभूविथ गुर्दयां बभूवथुः गुर्दयां बभूव गुर्दयां बभूव गुर्दयां बभूविव गुर्दयां बभूविम। असः अनुप्रयोगे गुर्दयामास गुर्दयामासतुः गुर्दयामासुः गुर्दयामासिथ गुर्दयामासथुः गुर्दयामास गुर्दयामास गुर्दयामासिव गुर्दयामासिम। ततः आत्मनेपदपक्षे गुर्दयान् चक्रे गुर्दयान् चक्राते गुर्दयान् चक्रिरे गुर्दयान् चक्रुषे गुर्दयान् चक्राथे गुर्दयान् चक्रुड्भे गुर्दयान् चक्रे गुर्दयान् चक्रुवहे गुर्दयान् चक्रुमहे। तदनन्तरं तत्र लुटि परस्मैपदपक्षे गुर्दयिता गुर्दयितारौ गुर्दयितारः गुर्दयितासि गुर्दयितास्थः गुर्दयितास्थ गुर्दयितास्मि गुर्दयितास्वः गुर्दयितास्मः आत्मनेपदपक्षे गुर्दयिता गुर्दयितारौ गुर्दयितारः गुर्दयितासे गुर्दयितासाथे गुर्दयिताध्वे गुर्दयिताहे गुर्दयितास्वहे गुर्दयितास्महे। ततः लृट् लकारे गुर्दयिष्यति गुर्दयिष्यतः गुर्दयिष्यन्ति गुर्दयिष्यसि गुर्दयिष्यथः गुर्दयिष्यथ गुर्दयिष्यामि गुर्दयिष्यावः गुर्दयिष्यामः आत्मनेपदपक्षे गुर्दयिष्यते गुर्दयिष्येते गुर्दयिष्यन्ते गुर्दयिष्यसे गुर्दयिष्येथे गुर्दयिष्यध्वे गुर्दयिष्ये गुर्दयिष्यावहे गुर्दयिष्यामहे। ततः लोटि परस्मैपदपक्षे गुर्दयतु गुर्दयतात् गुर्दयतां गुर्दयन्तु गुर्दय गुर्दयतात् गुर्दयतं गुर्दयत गुर्दयानि गुर्दयाव गुर्दयाम आत्मनेपदपक्षे गुर्दयतां गुर्दयेतां गुर्दयन्तां गुर्दयस्व गुर्दयेथां गुर्दयध्वं गुर्दयै गुर्दयावहै गुर्दयामहै। ततः लङि परस्मैपदपक्षे अगुर्दयत् अगुर्दयताम् अगुर्दयन् अगुर्दयः अगुर्दयतम् अगुर्दयत अगुर्दयम् अगुर्दयाव अगुर्दयाम आत्मनेपदपक्षे अगुर्दयत अगुर्दयेताम् अगुर्दयन्त अगुर्दयथाः अगुर्दयेथाम् अगुर्दयध्वम् अगुर्दये अगुर्दयावहि अगुर्दयामहि। विधिलिङि परस्मैपदपक्षे गुर्दयेत् गुर्दयेतां गुर्दयेयुः गुर्दयेः गुर्दयेतं गुर्दयेत गुर्दयेयं गुर्दयेव गुर्दयेम आत्मनेपदपक्षे गुर्दयेत गुर्दयेयातां गुर्दयेरन् गुर्दयेथाः गुर्दयेयाथां गुर्दयेध्वं गुर्दयेय गुर्दयेवहि गुर्दयेमहि। आशीर्लिङि परस्मैपदपक्षे गुर्द्यात् गुर्द्यास्तां गुर्द्यासुः गुर्द्याः गुर्द्यास्तं गुर्द्यास्त गुर्द्यासं गुर्द्यास्व गुर्द्यास्म आत्मनेपदपक्षे गुर्दयीषीष्ठ गुर्दयीषीयास्तां गुर्दयीषीरन् गुर्दयीषीष्ठाः गुर्दयीषीयास्तां गुर्दयीषीध्वं गुर्दयीषीय गुर्दयीषीवहि गुर्दयीषीमहि। ततः लुङि परस्मैपदपक्षे अजुगुर्दत् अजुगुर्दताम् अजुगुर्दन् अजुगुर्दः अजुगुर्दतम् अजुगुर्दत अजुगुर्दम् अजुगुर्दाव अजुगुर्दाम आत्मनेपदपक्षे अजुगुर्दत अजुगुर्देताम् अजुगुर्दन्त अजुगुर्दथाः अजुगुर्देथाम् अजुगुर्दध्वम् अजुगुर्दे अजुगुर्दावहि अजुगुर्दामहि। इति लुङि लृङ् लकारे अगुर्दयिष्यत् अगुर्दयिष्यताम् अगुर्दयिष्यन् अगुर्दयिष्यः अगुर्दयिष्यतम् अगुर्दयिष्यत अगुर्दयिष्यम् अगुर्दयिष्याव अगुर्दयिष्याम आत्मनेपदपक्षे अगुर्दयिष्यत अगुर्दयिष्येताम् अगुर्दयिष्यन्त अगुर्दयिष्यथाः अगुर्दयिष्येथाम् अगुर्दयिष्यध्वम् अगुर्दयिष्ये अगुर्दयिष्यावहि अगुर्दयिष्यामहि। इति अत्र रूप
रूपाणि वर्तन्ते। अग्रे दृश्यते कौमुद्यां मूले जसि रक्षणे मोक्षणे इति केचित् इदित् अस्ति धातुः, अतः णिचः पक्षे जंसयति, णिजभावपक्षे जंसति, नाम इदित् करणं णिचः पाक्षिकत्वे लिङ्गम् इति सिद्धान्तात्। अस्य णिचि आदौ रूपाणि वदामः। तत्र लटि परस्मैपदे जंसयति, जंसयतः, जंसयन्ति, जंसयसि, जंसयथः, जंसयथ, जंसयामि, जंसयावः, जंसयामः। आत्मनेपदपक्षे जंसयते, जंसयेते, जंसयन्ते, जंसयसे, जंसयेथे, जंसयध्वे, जंसये, जंसयावहे, जंसयामहे। ततः लिटि परस्मैपदपक्षे जंसयान् चकार, जंसयान् चक्रतुः, जंसयान् चक्रुः, जंसयान् चकर्थ, जंसयान् चक्रथुः, जंसयान् चक्र, जंसयान् चकार, जंसयान् चकर, जंसयान् चक्रुव, जंसयान् चक्रुम। भुवः पक्षे भुवः अनुप्रयोग जंसयां बभूव, जंसयां बभूवतुः, जंसयां बभूवुः, जंसयां बभूविथ, जंसयां बभूवथुः, जंसयां बभूव, जंसयां बभूव, जंसयां बभूविव, जंसयां बभूविम। असः अनुप्रयोगे जंसयामास, जंसयामासतुः, जंसयामासुः, जंसयामासिथ, जंसयामासतुः, जंसयामास, जंसयामास, जंसयामासिव, जंसयामासिम। आत्मनेपदपक्षे जंसयान् चक्रे, जंसयान् चक्राते, जंसयान् चक्रिरे, जंसयान् चक्रुषे, जंसयान् चक्राथे, जंसयान् चक्रुड्भे, जंसयान् चक्रे, जंसयान् चक्रुवहे, जंसयान् चक्रुमहे। तदनन्तरं लुटि परस्मैपदपक्षे जंसयिता, जंसयितारौ, जंसयितारः, जंसयितासि, जंसयितास्थः, जंसयितास्थ, जंसयितास्मि, जंसयितास्वः, जंसयितास्मः। आत्मनेपदपक्षे जंसयिता, जंसयितारौ, जंसयितारः, जंसयितासि, जंसयितासे, जंसयितासाथे, जंसयिताद्वे, जंसयिताहे, जंसयितास्वहे, जंसयितास्महे। ततः लृटि परस्मैपदपक्षे जंसयिष्यति, जंसयिष्यतः, जंसयिष्यन्ति, जंसयिष्यसि, जंसयिष्यथः, जंसयिष्यथ, जंसयिष्यामि, जंसयिष्यावः, जंसयिष्यामः। आत्मनेपदपक्षे जंसयिष्यते, जंसयिष्येते, जंसयिष्यन्ते, जंसयिष्यसे, जंसयिष्येथे, जंसयिष्यध्वे, जंसयिष्ये, जंसयिष्यावहे, जंसयिष्यामहे। ततः लोटि परस्मैपदपक्षे जंसयतु, जंसयतात्, जंसयतां, जंसयन्तु, जंसय, जंसयतात्, जंसयतं, जंसयत, जंसयानि, जंसयाव, जंसयाम। आत्मनेपदपक्षे जंसयतां, जंसयेतां, जंसयन्तां, जंसयस्व, जंसयेथां, जंसयध्वं, जंसयै, जंसयावहै, जंसयामहै। ततः लङि परस्मैपदपक्षे अजंसयत्, अजंसयताम्, अजंसयन्, अजंसयः, अजंसयतम्, अजंसयत, अजंसयम्, अजंसयाव, अजंसयाम। आत्मनेपदपक्षे अजंसयत, अजंसयेताम्, अजंसयन्त, अजंसयथाः, अजंसयेथाम्, अजंसयध्वम्, अजंसये, अजंसयावहि, अजंसयामहि। ततः विधिलिङि परस्मैपदपक्षे जंसयेत्, जंसयेतां, जंसयेयुः, जंसयेः, जंसयेतं, जंसयेत, जंसयेयं, जंसयेव, जंसयेम। आत्मनेपदपक्षे जंसयेत, जंसयेयातां, जंसयेरन्, जंसयेथाः, जंसयेयाथां, जंसयेध्वं, जंसयेय, जंसयेवहि, जंसयेमहि। आशीर्लिङि परस्मैपदपक्षे जंस्यात्, जंस्यास्तां, जंस्यासुः, जंस्याः, जंस्यास्तं, जंस्यास्त, जंस्यासं, जंस्यास्व, जंस्यास्म। आत्मनेपदपक्षे जंसयिषीष्ट, जंसयिषीयास्तां, जंसयिषीरन्, जंसयिषीष्ठाः, जंसयिषीयास्तां, जंसयिषीढ्वं, जंसयिषीय, जंसयिषीवहि, जंसयिषीमहि। ततः
अग्रे लुङि परस्मैपदपक्षे अजजन्सत् अजजन्सताम् अजजन्सन् अजजन्सः अजजन्सतम् अजजन्सता अजजन्सम् अजजन्साव अजजन्साम आत्मनेपदपक्षे अजजन्सता अजजन्सेताम् अजजन्सन्त अजजन्सथाः अजजन्सेथाम् अजजन्सध्वम् अजजन्से अजजन्सावहि अजजन्सामहि लृटि परस्मैपदपक्षे क्षन्तव्ये लृङि परस्मैपदपक्षे अजन्सयिष्यत् अजन्सयिष्यताम् अजन्सयिष्यन् अजन्सयिष्यः अजन्सयिष्यतम् अजन्सयिष्यता अजन्सयिष्यम् अजन्सयिष्याव अजन्सयिष्याम आत्मनेपदपक्षे अजन्सयिष्यता अजन्सयिष्येताम् अजन्सयिष्यन्त अजन्सयिष्यथाः अजन्सयिष्येथाम् अजन्सयिष्यध्वम् अजन्सयिष्ये अजन्सयिष्यावहि अजन्सयिष्यामहि ततः णिजभावपक्षे लटि जंसति जंसतः जंसन्ति जंससि जंसतः जंसथ जंसामि जंसावः जंसामः लिटि जजंस जजंसतुः जजंसुः जजंसिथ जजंसथुः जजंस जजंस जजंसिव जजंसिम लुटि जंसिता जंसितारौ जंसितारः जंसितासि जंसितास्थः जंसितास्थ जंसितास्मि जंसितास्वः जंसितास्मः लृटि जंसिष्यति जंसिष्यतः जंसिष्यन्ति जंसिष्यसि जंसिष्यथः जंसिष्यथ जंसिष्यामि जंसिष्यावः जंसिष्यामः लोटि जंसतु जंसतात् जंसतां जंसन्तु जंस जंसतात् जंसतं जंसता जंसानि जंसाव जंसाम लङि अजंसता अजंसेताम् अजंसन्ता अजंसत् नैव अजंसत् अजंसत् परस्मैपदपक्षे रूपाणि परस्मैपदी रूपाणि एव भवन्ति अतः पुनः वदामि लङि अजंसत् अजंसताम् अजंसन् अजंसः अजंसतम् अजंसता अजंसम् अजंसाव अजंसाम विधिलिङि जंसेत् जंसेतां जंसेयुः जंसेः जंसेतं जंसेत जंसेयं जंसेव जंसेम आशीर्लिङि जंस्यात् जंस्यास्तां जंस्यासुः जंस्याः जंस्यास्तं जंस्यास्त जंस्यासं जंस्यास्व जंस्यास्म लुङि अजंसीत् अजंसिष्टाम् अजंसिषुः अजंसीः अजंसिष्टम् अजंसिष्टा अजंसिषम् अजंसिष्व अजंसिष्म लृङि अजंसिष्यत् अजंसिष्यताम् अजंसिष्यन् अजंसिष्यः अजंसिष्यतम् अजंसिष्यत अजंसिष्यम् अजंसिष्याव अजंसिष्याम इति अत्र इमानि रूपाणि भवन्ति। अग्रे धातुः दृश्यते ईडस्तुतौ स्तुत्यर्थकः एष धातुः वर्तते। ततः अस्य लटि परस्मैपदपक्षे णिचि ईडयति ईडयतः ईडयन्ति ईडयसि ईडयथः ईडयथ ईडयामि ईडयावः ईडयामः आत्मनेपदपक्षे ईडयते ईडयेते ईडयन्ते ईडयसे ईडयथे ईडये ईडयध्वे ईडये ईडयावहे ईडयामहे लिटि परस्मैपदपक्षे ईडयाञ्चकार ईडयाञ्चक्रतुः ईडयाञ्चक्रुः ईडयाञ्चकर्थ ईडयाञ्चक्रतुः ईडयाञ्चक्र ईडयाञ्चकार ईडयाञ्चकर ईडयाञ्चकृव ईडयाञ्चकृम भुवः अनुप्रयोगे ईडयां बभूव ईडयां बभूवतुः ईडयां बभूवुः ईडयां बभूविथ ईडयां बभूवथुः ईडयां बभूव ईडयां बभूव ईडयां बभूविव ईडयां बभूविम असः अनुप्रयोगे ईडयामास ईडयामासतुः ईडयामासुः ईडयामासिथ ईडयामासथुः ईडयामास ईडयामास ईडयामासिव ईडयामासिम ततः क्रियः अनुप्रयोगे ईडयाञ्चक्रे ईडयाञ्चक्राते ईडयाञ्चक्रिरे ईडयाञ्चकृषे ईडयाञ्चक्राथे ईडयाञ्चकृढ्वे ईडयाञ्चक्रे ईडयाञ्चकृवहे ईडयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे
ईडयिता ईडयितारौ ईडयितारः ईडयितासि ईडयितास्थः ईडयितास्था ईडयितास्मि ईडयितास्वः ईडयितास्मः आत्मनेपदपक्षे ईडयिता ईडयितारौ ईडयितारः ईडयितासि ईडयितासे ईडयितासाथे ईडयिताद्वे ईडयिताहे ईडयितास्वहे ईडयितास्महे। ततः लृटि परस्मैपदपक्षे ईडयिष्यति ईडयिष्यतः ईडयिष्यन्ति ईडयिष्यसि ईडयिष्यथः ईडयिष्यथ ईडयिष्यामि ईडयिष्यावः ईडयिष्यामः आत्मनेपदपक्षे ईडयिष्यते ईडयिष्येते ईडयिष्यन्ते ईडयिष्यसे ईडयिष्येथे ईडयिष्यध्वे ईडयिष्ये ईडयिष्यावहे ईडयिष्यामहे। ततः लोटि परस्मैपदपक्षे ईडयतु ईडयतात् ईडयताम् ईडयन्तु ईडय ईडयतात् ईडयतम् ईडयत ईडयानि ईडयाव ईडयाम आत्मनेपदपक्षे ईडयताम् ईडयताम् ईडयेताम् ईडयन्ताम् ईडयस्व ईडयेथाम् ईडयध्वम् ईडयै ईडयावहै ईडयामहि ईडयामहै। अयं धातुः अजादिः अतः लङि आडजादीनाम् आटश्चेति स्मर्तव्यं। परस्मैपदपक्षे ऐडयत् ऐडयताम् ऐडयन् ऐडयः ऐडयतम् ऐडयत ऐडयम् ऐडयाव ऐडयाम आत्मनेपदपक्षे ऐडयत ऐडयेताम् ऐडयन्त ऐडयथाः ऐडयेथाम् ऐडयध्वम् ऐडयै ऐडये ऐडयावहि ऐडयामहि। विधिलिङ्गि परस्मैपदपक्षे ईडयेत् ईडयेताम् ईडयेयुः ईडयेः ईडयेतम् ईडयेत ईडयेयम् ईडयेव ईडयेम आत्मनेपदपक्षे ईडयेत ईडयेयाताम् ईडयेरन् ईडयेथाः ईडयेयाथाम् ईडयेध्वम् ईडयेय ईडयेवहि ईडयेमहि। तथा आशीलिङ्गि परस्मैपदपक्षे ईड्यात् ईड्यास्ताम् ईड्यासुः ईड्याः ईड्यास्तम् ईड्यास्त ईड्यासम् ईड्यास्व ईड्यास्म आत्मनेपदपक्षे ईडयिषीष्ट ईडयिषीष्ट ईडयिषीयास्ताम् ईडयिषीरन् ईडयिषीष्ठाः ईडयिषीयास्थाम् ईडयिषीढ्वम् ईडयिषीय ईडयिषीवहि ईडयिषीमहि इति इमानि अत्र रूपाणि भवन्ति। लुङि अपि आडजादीनाम् आटश्चेति स्मर्तव्यं। परस्मैपदपक्षे ऐडिडत् ऐडिडताम् ऐडिडन् ऐडिडः ऐडिडतम् ऐडिडत ऐडिडम् ऐडिडाव ऐडिडाम आत्मनेपदपक्षे ऐडिडत ऐडिडेताम् ऐडिडन्त ऐडिडथाः ऐडिडेथाम् ऐडिडध्वम् ऐडिडे ऐडिडावहि ऐडिडामहि। लृङि अपि आडजादीनाम् आटश्च परस्मैपदपक्षे ऐडयिष्यत् ऐडयिष्यताम् ऐडयिष्यन् ऐडयिष्यः ऐडयिष्यतम् ऐडयिष्यत ऐडयिष्यम् ऐडयिष्याव ऐडयिष्याम आत्मनेपदपक्षे ऐडयिष्यत ऐडयिष्येताम् ऐडयिष्यन्त ऐडयिष्यथाः ऐडयिष्येथाम् ऐडयिष्यध्वम् ऐडयिष्ये ऐडयिष्यावहि ऐडयिष्यामहि। तदनन्तरं धातुः वर्तते जसु हिंसायाम् इति। हिंसार्थकः एषः धातुः। ण्यन्तः जसि इति भवति। नैव उपधः वृद्धिः अपि अत्र स्मर्तव्या, अतः जासि इति भवति। अस्य लटि परस्मैपदपक्षे जासयति जासयतः जासयन्ति जासयसि जासयथः जासयथ जासयामि जासयावः जासयामः आत्मनेपदपक्षे जासयते जासयेते जासयन्ते जासयसे जासयेथे जासयध्वे जासये जासयावहे जासयामहे। लिटि परस्मैपदपक्षे जासयाञ्चकार जासयाञ्चक्रतुः जासयाञ्चक्रुः जासयाञ्चकर्थ जासयाञ्चक्रतुः जासयाञ्चक्र जासयाञ्चकार जासयाञ्चकर जासयाञ्चकृव जासयाञ्चकृम। ततः
भुवः अनुप्रयोग जासयां बभूव जासयां बभूवतुः जासयां बभूवुः जासयां बभूविथ जासयां बभूवथुः जासयां बभूव जासयां बभूव जासयां बभूविव जासयां बभूविम असः अनुप्रयोगे जासयामास जासयामासतुः जासयामासुः जासयामासिथ जासयामासथुः जासयामास जासयामास जासयामासिव जासयामासिम। ततः आत्मनेपदपक्षे जासयांचक्रे जासयांचक्राते जासयांचक्रिरे जासयांचकृषे जासयांचक्राथे जासयांचकृढ्ढे जासयांचक्रे जासयांचकृवहे जासयांचकृमहे। लूटि परस्मैपदपक्षे जासयिता जासयितारौ जासयितारः जासयितासि जासयितास्थः जासयितास्थ जासयितास्मि जासयितास्वः जासयितास्मः। आत्मनेपदपक्षे जासयिता जासयितारौ जासयितारः जासयितासे जासयितासाथे जासयिताध्वे जासयिताहे जासयितास्वहे जासयितास्महे। लृटिपरस्मैपदपक्षे जासयिष्यति जासयिष्यतः जासयिष्यन्ति जासयिष्यसि जासयिष्यथः जासयिष्यथ जासयिष्यामि जासयिष्यावः जासयिष्यामः। आत्मनेपदपक्षे जासयिष्यते जासयिष्येते जासयिष्यन्ते जासयिष्यसे जासयिष्येथे जासयिष्यध्वे जासयिष्ये जासयिष्यावहे जासयिष्यामहे। ततः लोटि परस्मैपदपक्षे जासयतु जासयतात् जासयतां जासयन्तु जासय जासयतात् जासयतं जासयत जासयानि जासयाव जासयाम। आत्मनेपदपक्षे जासयतां जासयेतां जासयन्तां जासयस्व जासयेथां जासयध्वं जासयै जासयावहै जासयामहै। लङि परस्मैपदपक्षे अजासयत् अजासयताम् अजासयन् अजासयः अजासयतम् अजासयत अजासयम् अजासयाव अजासयाम। आत्मनेपदपक्षे अजासयत अजासयेताम् अजासयन्त अजासयथाः अजासयेथाम् अजासयध्वम् अजासये अजासयावहि अजासयामहि। विधिलिङ्गि परस्मैपदपक्षे जासयेत जासयेतां जासयेयुः जासयेः जासयेतं जासयेत जासयेयं जासयेव जासयेम। आत्मनेपदपक्षे जासयेत जासयेयातां जासयेरन् जासयेथाः जासयेयाथां जासयेध्वं जासयेय जासयेवहि जासयेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे जास्यात् जास्यास्तां जास्यासुः जास्याः जास्यास्तं जास्यास्त जास्यासं जास्यास्व जास्यास्म। आत्मनेपदपक्षे जासयिषीष्ट जासयिषीयास्तां जासयिषीर्न् जासयिषीष्ठाः जासयिषीयास्थां जासयिषीढ्वं जासयिषीय जासयिषीवहि जासयिषीमहि। लुङि परस्मैपदपक्षे अजीजसत् अजीजसत् अजीजसताम् अजीजसन् अजीजसः अजीजसतम् अजीजसत अजीजसम् अजीजसाव अजीजसाम। आत्मनेपदपक्षे अजीजसत अजीजसेताम् अजीजसन्त अजीजसथाः अजीजसेथाम् अजीजसध्वम् अजीजसे अजीजसावहि अजीजसामहि। ततः लृङि परस्मैपदपक्षे अजासयिष्यत् अजासयिष्यताम् अजासयिष्यन् अजासयिष्यः अजासयिष्यतम् अजासयिष्यत अजासयिष्यम् अजासयिष्याव अजासयिष्याम। आत्मनेपदपक्षे अजासयिष्यत अजासयिष्येताम् अजासयिष्यन्त अजासयिष्यथाः अजासयिष्येथाम् अजासयिष्यध्वम् अजासयिष्ये अजासयिष्यावहि अजासयिष्यामहि इति अत्र रूपाणि भवन्ति। ततः अग्रे धातुः भवति पिडि पिडि सङ्घाते सङ्घातार्थे अयं धातुः भवति। इदित्वात् नुं भवति णन्तः पिण्डि एषः धातुः सम्पद्यते। णिचः अत्र पाक्षिकत्वं भवति। अतः आदौ णिचि परस्मैपदे रूपाणि वदामः। तत्रापि लटि परस्मैपदे
पिण्डयान् चकार पिण्डयान् चक्रतुः पिण्डयान् चक्रुः पिण्डयान् चकर्थ क्षन्तव्यः लटि खलु वक्तव्यानि पिण्डयति पिण्डयतः पिण्डयन्ति पिण्डयसि पिण्डयथः पिण्डयथः पिण्डयामि पिण्डयावः पिण्डयामः आत्मनेपदपक्षे पिण्डयते पिण्डयेते पिण्डयन्ते पिण्डयसे पिण्डयेथे पिण्डयध्वे पिण्डये पिण्डयावहे पिण्डयामहे लिटि पिण्डयान् चकार पिण्डयान् चक्रतुः पिण्डयान् चक्रुः पिण्डयान् चकर्थ पिण्डयान् चक्रथुः पिण्डयान् चक्र पिण्डयान् चकार पिण्डयान् चकर पिण्डयान् चक्रुव पिण्डयान् चक्रुम भुवः अनुप्रयोगे पिण्डयां बभूव पिण्डयां बभूवतुः पिण्डयां बभूवुः पिण्डयां बभूविथ पिण्डयां बभूवथुः पिण्डयां बभूव पिण्डयां बभूव पिण्डयां बभूविव पिण्डयां बभूविम असः अनुप्रयोगे पिण्डयामास पिण्डयामासतुः पिण्डयामासुः पिण्डयामासिथ पिण्डयामासथुः पिण्डयामास पिण्डयामास पिण्डयामासिव पिण्डयामासिम भुवः अनुप्रयोगे पिण्डयां बभूव पिण्डयां बभूवतुः पिण्डयां बभूवुः पिण्डयां नैव आत्मनेपदपक्षे भुवः असः अनुप्रयोगे तु उक्तानि पिण्डयान् चक्रे पिण्डयान् चक्राते पिण्डयान् चक्रिरे पिण्डयान् चकृषे पिण्डयान् चक्राथे पिण्डयान् चकृड्भे पिण्डयान् चक्रे पिण्डयान् चक्रुवहे पिण्डयान् चक्रुमहे ततः लोटि परस्मैपदपक्षे पिण्डयिता पिण्डयितारौ पिण्डयितारः पिण्डयितासि पिण्डयितास्थः पिण्डयितास्थ पिण्डयितास्मि पिण्डयितास्वः पिण्डयितास्मः आत्मनेपदपक्षे पिण्डयिता पिण्डयितारौ पिण्डयितारः पिण्डयितासे पिण्डयितासाथे पिण्डयिताध्वे पिण्डयिताहे पिण्डयितास्वहे पिण्डयितास्महे ततः लृटि परस्मैपदपक्षे पिण्डयिष्यति पिण्डयिष्यतः पिण्डयिष्यन्ति पिण्डयिष्यसि पिण्डयिष्यथः पिण्डयिष्यथ पिण्डयिष्यामि पिण्डयिष्यावः पिण्डयिष्यामः आत्मनेपदपक्षे पिण्डयिष्यते पिण्डयिष्येते पिण्डयिष्यन्ते पिण्डयिष्यसे पिण्डयिष्येथे पिण्डयिष्यध्वे पिण्डयिष्ये पिण्डयिष्यावहे पिण्डयिष्यामहे ततः लोटि परस्मैपदपक्षे पिण्डयतु पिण्डयतात् पिण्डयतां पिण्डयन्तु पिण्डय पिण्डयतात् पिण्डयतं पिण्डयत पिण्डयानि पिण्डयाव पिण्डयाम आत्मनेपदपक्षे पिण्डयतां पिण्डयेतां पिण्डयन्तां पिण्डयस्व पिण्डयेथां पिण्डयध्वं पिण्डयै पिण्डयावहै पिण्डयामहै ततः लङि परस्मैपदपक्षे अपिण्डयत् अपिण्डयताम् अपिण्डयन् अपिण्डयः अपिण्डयतम् अपिण्डयत अपिण्डयम् अपिण्डयाव अपिण्डयाम आत्मनेपदपक्षे अपिण्डयत अपिण्डयेताम् अपिण्डयन्त अपिण्डयथाः अपिण्डयेथाम् अपिण्डयध्वम् अपिण्डये अपिण्डयावहि अपिण्डयामहि ततः विधिलिङि परस्मैपदपक्षे पिण्डयेत् पिण्डयेतां पिण्डयेयुः पिण्डयेः पिण्डयेतं पिण्डयेत पिण्डयेयं पिण्डयेव पिण्डयेम आत्मनेपदपक्षे पिण्डयेत पिण्डयेयातां पिण्डयेरन् पिण्डयेथाः पिण्डयेयाथां पिण्डयेध्वं पिण्डयेय पिण्डयेवहि पिण्डयेमहि आशीर्लिङि परस्मैपदपक्षे पिण्ड्यात् पिण्ड्यास्तां पिण्ड्यासुः पिण्ड्याः पिण्ड्यास्तं पिण्ड्यास्त पिण्ड्यासं पिण्ड्यास्व पिण्ड्यास्म आत्मनेपदपक्षे पिण्डयिशीष्ट पिण्डयिषीयास्तां पिण्डयिषीरन् पिण्डयिशीष्ठाः पिण्डयिषीयास्थां पिण्डयिषीढ्वं पिण्डयिषीय पिण्डयिषीवहि पिण्डयिषीमहि लङि परस्मैपदपक्षे अपिपिण्डत् अपिपिण्डताम् अपिपिण्डन् अपिपिण्डः अपिपिण्डतम् अपिपिण्डत अपिपिण्डम् अपिपिण्डाव अपिपिण्डाम आत्मनेपदपक्षे अपिपिण्डत अपिपिण्डेताम् अपिपिण्डन्त अपिपिण्डथाः अपिपिण्डेथाम् अपिपिण्डध्वम् अपिपिण्डे अपिपिण्डावहि अपिपिण्डामहि लृङि परस्मैपदपक्षे अपिण्डयिष्यत् अपिण्डयिष्यताम् अपिण्डयिष्यन् अपिण्डयिष्यः अपिण्डयिष्यतम् अपिण्डयिष्यत अपिण्डयिष्यम् अपिण्डयिष्याव अपिण्डयिष्याम आत्मनेपदपक्षे अपिण्डयिष्यत अपिण्डयिष्येताम् अपिण्डयिष्यन्त अपिण्डयिष्यथाः अपिण्डयिष्येथाम् अपिण्डयिष्यध्वम् अपिण्डयिष्ये अपिण्डयिष्यावहि अपिण्डयिष्यामहि ततः निजभावपक्षे लटि
पिण्डति पिण्डतः पिण्डन्ति पिण्डसि पिण्डथः पिण्डथः पिण्डामि पिण्डावः पिण्डामः। लिटि पिपिण्ड पिपिण्डतुः पिपिण्डुः पिपिण्डिथ पिपिण्डत्थुः पिपिण्ड पिपिण्ड पिपिण्डिव पिपिण्डिम। लुटि पिण्डिता पिण्डितारौ पिण्डितारः पिण्डितासि पिण्डितास्थः पिण्डितास्थः पिण्डितास्मि पिण्डितास्वः पिण्डितास्मः। लृटि पिण्डिष्यति पिण्डिष्यतः पिण्डिष्यन्ति पिण्डिष्यसि पिण्डिष्यथः पिण्डिष्यथ पिण्डिष्यामि पिण्डिष्यावः पिण्डिष्यामः। लोटि पिण्डतु पिण्डतात् पिण्डतां पिण्डन्तु पिण्डपिण्डतात् पिण्डतं पिण्डता पिण्डानि पिण्डाव पिण्डाम। लङि अपिण्डत् अपिण्डताम् अपिण्डन् अपिण्डः अपिण्डतम् अपिण्डता अपिण्डम् अपिण्डाव अपिण्डाम। विधिलिङि पिण्डेत् पिण्डेतां पिण्डेयुः पिण्डेः पिण्डेतं पिण्डेत पिण्डेयं पिण्डेव पिण्डेम। आशीर्लिङि पिण्ड्यात् पिण्ड्यास्तां पिण्ड्यासुः पिण्ड्याः पिण्ड्यास्तं पिण्ड्यास्त पिण्ड्यासं पिण्ड्यास्व पिण्ड्यास्म। लुङि अपिण्डीत् अपिण्डिष्टाम् अपिण्डिषुः अपिण्डीः अपिण्डिष्टम् अपिण्डिष्ट अपिण्डिषम् अपिण्डिष्या अपिण्डिष्व अपिण्डिष्म। लृङि अपिण्डिष्यत् अपिण्डिष्यताम् अपिण्डिष्यन् अपिण्डिष्यः अपिण्डिष्यतम् अपिण्डिष्यत अपिण्डिष्यम् अपिण्डिष्याव अपिण्डिष्याम इति अत्र रूपाणि भवन्ति। अग्रे धातुः अस्ति रुषरोषे। अत्र पाठभेदः अपि अस्ति। केचन रुट इत्येवमपि एतं धातुं पठन्ति, रुट इत्येकेत्यपि उक्तमस्ति। रुष इत्यस्य णिचि लघुपदगुणे च सरि रोषि इति धातुः सिद्धः भवति। अकर्मकः एषः धातुः। अस्य लटि परस्मैपदपक्षे रोषयति रोषयतः रोषयन्ति रोषयसि रोषयथः रोषयथ रोषयामि रोषयावः रोषयामः। आत्मनेपदपक्षे रोषयते रोषयेते रोषयन्ते रोषयसे रोषयेथे रोषयध्वे रोषये रोषयावहे रोषयामहे। ततः लिटि परस्मैपदपक्षे रोषयान् चकार रोषयान् चक्रतुः रोषयान् चक्रुः रोषयान् चकर्थ रोषयान् चक्रथुः रोषयान् चक्र रोषयान् चकार रोषयान् चकर रोषयान् चक्रुव रोषयान् चक्रुम। भुवः अनुप्रयोगे रोषयां बभूव रोषयां बभूवतुः रोषयां बभूवुः रोषयां बभूविध रोषयां बभूवथुः रोषयां बभूव रोषयां बभूव रोषयां बभूविव रोषयां बभूविम। असः अनुप्रयोगे रोषयामास रोषयामासतुः रोषयामासुः रोषयामासिथ रोषयामासथुः रोषयामास रोषयामास रोषयामासिव रोषयामासिम। ततः लुटि परस्मैपदपक्षे रोषयिता रोषयितारो रोषयितारः रोषयितासि रोषयितास्थः रोषयितास्थ रोषयितास्मि रोषयितास्वः रोषयितास्मः। लिटि आत्मनेपदेन उक्तानि खलु मया वदामि। रोषयान् चक्रे रोषयान् चक्राते रोषयान् चक्रिरे रोषयान् चक्रुषे रोषयान् चक्राथे रोषयान् चक्रुड्वे रोषयान् चक्रे रोषयान् चक्रुवे रोषयान् चक्रुमे। अधुना लुटि रोषयिता रोषयितारो रोषयितारः रोषयितासि रोषयितास्थः रोषयितास्थ रोषयितास्मि रोषयितास्वः रोषयितास्मः। आत्मनेपदपक्षे रोषयिता रोषयितारो रोषयितारः रोषयितासे रोषयितासाथे रोषयिताध्वे रोषयिताहे रोषयितास्वहे रोषयितास्महे। ततः लृटि परस्मैपदपक्षे रोषयिष्यति रोषयिष्यतः रोषयिष्यन्ति रोषयिष्यसि रोषयिष्यथः रोषयिष्यथ रोषयिष्यामि रोषयिष्यावः रोषयिष्यामः। आत्मनेपदपक्षे रोषयिष्यते रोषयिष्येते रोषयिष्यन्ते रोषयिष्यसे रोषयिष्येथे रोषयिष्यध्वे रोषयिष्ये रोषयिष्यावहे रोषयिष्यामहे। लोटि परस्मैपदपक्षे रोषयतु रोषयतात् रोषयतां रोषयन्तु रोषय रोषयतात् रोषयतं रोषयत रोषयाणि रोषयाव रोषयाम। आत्मनेपदपक्षे रोषयतां रोषयेतां रोषयन्तां रोषयस्व रोषयेथां रोषयध्वं रोषयै रोषयावहै रोषयामहै इति इमानि रूपाणि अत्र भवन्ति। अन्येषु लकारेषु अवशिष्टानि रूपाणि अग्रिमे पाठे वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिमं
तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 19 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।